नमः सर्वेभ्यः। अद्य समासवर्गस्य 12 पाठः। अद्य वयं बहुव्रीहिसमासे लिङ्गसम्बद्धान् कांश्चन नियमान् पश्यामः। बहुव्रीहिसमासे समस्तपदस्य किं लिङ्गं भवति, तस्य किं रूपं भवति, तथा पूर्वपदं स्त्रीलिङ्गम् अस्ति चेत् किं भवति इत्यादि वयमद्य पश्यामः। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि, गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। गतवर्गे वयं बहुव्रीहि समासस्य विषये किञ्चित् ज्ञातवन्तः। बहुव्रीहिसमासः अन्यपदार्थप्रधानः, अर्थात् समासे ययोः पदयोः श्रवणं भवति तयोः अर्थम् अतिरिच्य अन्यस्य पदार्थस्य प्राधान्यं भवति. So the two words which we hear in the samastapada, so their meaning is not neither of their meanings is the final intended meaning. So the final intended meaning is something related to these two, but not directly these two. So such a samasa is identified as bahuvrihi samasa. तत्र बहुव्रीहि समासे पञ्च प्रभेदाः सन्ति. आदौ समानाधिकरण बहुव्रीहिः द्रष्टव्यः. सामानाधिकरण्यम् इत्युक्ते द्वयोः पदार्थयोः समानविभक्तिकत्वम्. So samanadhikaranya is where two words refer to the same object. Okay, say pitam is yellow, something which is yellow, and ambaram is a cloth. Now that pita, the padartha of pita, is the same as the padartha of ambara. Ataha samanadhikaranyam asti. सामान्यतः यत्र सामानाधिकरण्यं भवति तत्र विभक्तिः अपि समानमेव भवति. एवञ्च समानाधिकरण बहुव्रीहि समासे प्रथमान्तं विशेषणं प्रथमान्तेन विशेष्येण सह समासं प्राप्नोति. पूर्वपदमपि प्रथमा विभक्तौ भवति, उत्तरपदम् अपि प्रथमा विभक्तौ भवति, विशेषणं विशेष्यं भवति इति सामान्य नियमः. उदाहरणानि बहूनि दृष्टानि. पीतम् अम्बरं यस्य सह पीताम्बरः, कृतं भोजनं येन सह कृतभोजनः, वीराः पुरुषाः यस्मिन् सह वीरपुरुषः, बहुधनं यस्य सह बहुधनः इत्यादि. अत्र बहुव्रीहि समासे सम्बन्धं बोधयितुं यस्य येन इत्यादि यत् शब्दः उपयुज्यते. तत्र अर्थम् आश्रित्य भिन्नासु विभक्तिषु भवति. So the purvapada and uttarapada are both always in prathama vibhakti, but the yat shabda can be in any vibhakti from dvitiya to saptami based on the meaning. Artham ashritya yat shabdasya vibhaktihi bhavati iti asmabhihi drishtam. अत्र कश्चित् प्रश्नः, वीरपुरुषः इति बहुवचनं वा इति. न, वीरपुरुषः इति एकवचनं. यस्मिन् ग्रामे नगरे वा वीराः पुरुषाः सन्ति सः ग्रामः वीरपुरुषः इति कथ्यते. तत्र विग्रहवाक्ये वचनं नियतं न भवति. You can say वीरः पुरुषः यस्मिन् सः, वीरौ पुरुषौ यस्मिन् सः, और वीराः पुरुषाः यस्मिन् सः. सर्वत्रापि समस्तपदं वीरपुरुषः इत्येव भवति. किन्तु एकस्मिन् ग्रामे एकः वा द्वौ वा वीरौ स्तः चेत् सः ग्रामः वीरपुरुषः इति न कथ्यते.
So you won't identify a village or a city as Veera Purusha if only one or two Veeras are there. It is called Veera Purusha because it is like the whole village is Velaras. Ataha tatra arthanugunam bahuvachanam prayujyate. Even though theoretically whatever the vachana, your samastapada is the same, punaha sarvatrapi arthaha kaha iti chintaniyam. एवमेव पीतम् अम्बरं यस्य सः इत्युच्यते, तत्र पीतानि अम्बराणि यस्य सः इत्यपि वक्तुं शक्यते. तत्र समस्तपदे भेदः न ज्ञायते. इदानीं ततः समानाधिकरणबहुव्रीहौ एतदपि ज्ञातवन्तः, कथं लिङ्गं कथं निर्णीयते. लिङ्गत्रये अपि समस्तपदं भवति. तत्र येन सह येन सा येन तत् इति अन्यपदार्थस्य यत् लिङ्गं तत् लिङ्गं समस्तपदस्य भवति. एवमेव वचनमपि तथा एव भवति इति ज्ञातवन्तः. अग्रे गच्छामः. अद्यापि इतोपि समानाधिकरणबहुव्रीहि समासस्य बहूनि उदाहरणानि पश्यामः. यथा यथा अभ्यासः क्रियते तथा तथा स्पष्टता भवति. ओके, अत्र अन्यः प्रश्नः अस्ति. वर्गस्य अन्ते तस्य उत्तरं दास्यामि. अद्यतनपाठं किञ्चित् पठामः. यत्र स्त्रीलिङ्गपदानि भवन्ति, अर्थात् स्त्रीलिङ्गपदानां बहुव्रीहि समासः क्रियते. उदाहरणं ददामि. अधीता विद्या येन सह. तत्र समासे पदानि यानि भवन्ति तानि स्त्रीलिङ्गे सन्ति चेत् किं भवति? तत्र विशेषः अस्ति, अतः उच्यते. यदि आकारान्त स्त्रीलिङ्गशब्दाः भवन्ति, अधीता विद्या येन सह, अधीत विद्यः. धृता माला येन सह, धृतमालः. रूपवती भार्या यस्य सह, रूपवद् भार्यः. सुन्दरी भार्या यस्य सह, सुन्दर भार्यः. सो एतादृशं कर्मधारय समासे अपि दृष्टम्. अत्रापि भवति विशेषद्वयमस्ति. अत्र पूर्वपदे अपि विशेषः अस्ति, उत्तरपदे अपि विशेषः अस्ति. कः विशेषः? कोऽपि वदति वा? पूर्वपदस्य विशेषः अस्माभिः पूर्वमेव दृष्टः. कः विशेषः? कर्मधारय समासे अपि आसीत्. किं भवति? शोभा भगिनी. अत्र सुन्दरी रूपवती ईकारान्त स्त्रीलिङ्गम् अस्ति, परन्तु सुन्दर रूपवती इति भवति. किं तत्र कः नियमः? पुल्लिङ्गवत् भवति. सम्यक्. स्त्रीलिङ्गं पूर्वपदम् अस्ति चेत् पुल्लिङ्गवत् भवति. कर्मधारय समासे अपि एवं बहुव्रीहि समासे अपि. सुन्दरी इत्यस्ति सुन्दर, रूपवती रूपवत्, धृता धृत, अधीता अधीत. पुल्लिङ्गे यत् प्रातिपदिकं तत् प्रातिपदिकं भवति इति प्रथमम्. उत्तरपदे किमस्ति? विद्या विद्य, माला माल, भार्या भार्य. उत्तरपदे ह्रस्वः भवति. सो पूर्वपदस्य पुल्लिङ्गवत् रूपं भवति, उत्तरपदस्य ह्रस्वः भवति. यत्र आकारान्त स्त्रीलिङ्गानां बहुव्रीहि समासः क्रियते. अधीता विद्या येन सह, अधीत विद्यः. धृता माला येन सह, धृतमालः. रूपवती भार्या यस्य सह, रूपवद् भार्यः. सुन्दरी भार्या यस्य सह, सुन्दर भार्यः. पूर्वपदस्य पुल्लिङ्गवत् रूपं भवति, उत्तरपदस्य ह्रस्वः भवति.
अग्रे यदि ईकारान्त अथवा ऊकारान्त अथवा ऋकारान्त स्त्रीलिङ्गपदानां बहुव्रीहिः क्रियते तत्र किं भवति पूर्णाः नद्यः यस्मिन् सः say a country in which the rivers are full दुर्भाग्यवशात् अस्माकं देशे इदानीं नास्ति एवं भवतु इति आशास्महे किन्तु पूर्णाः नद्यः यस्मिन् सः देशः पूर्णनदीकः प्राप्ता वधूः येन सह प्राप्तवधूकः जीवन्ती माता यस्य सह जीवन्मातृकः सुन्दरी पत्नी यस्य सह सुन्दरपत्नीकः अत्र किं भवति पूर्वपदस्य समानं पूर्णा पूर्ण प्राप्ता प्राप्त जीवन्ती जीवत् जीवत् तत्र अनुनासिकसन्धिः अस्ति किन्तु जीवत् इति प्रातिपदिकं सुन्दरी सुन्दर पूर्वपदस्य पुल्लिङ्गवत् रूपं भवति उत्तरपदे क इति प्रत्ययः योज्यते पूर्णनदीकः प्राप्तवधूकः जीवन्मातृकः सो नदी वधू मातृ पत्नी इति प्रातिपदिकं तत्र अन्ते क इति प्रत्ययस्य योजनं क्रियते यत्र ईकारान्त ऊकारान्त अथवा ऋकारान्त स्त्रीलिङ्ग शब्दाः भवन्ति पूर्वपदस्य पुल्लिङ्गवत् रूपं भवति उत्तरपदस्य क प्रत्ययस्य योजनं क्रियते इति नियमः तत्र बहुभिः अग्रे अग्रे प्रश्नाः क्रियन्ते I suggest when I am explaining please listen सर्वे अंशाः उच्यन्ते पूर्णं श्रुत्वा अनन्तरं पुनः प्रश्नाः सन्ति चेत् पृच्छन्तु यः अंशः बहुभिः ज्ञातुमिष्यते अग्रे उच्यते इदानीं यदुच्यते तत् सावधानं शृण्वन्तु आकारान्तम् अस्ति चेत् पूर्वपदस्य पुल्लिङ्गवत् भवति उत्तरपदस्य ह्रस्वः भवति ई उ ऋकारान्ताः सन्ति चेत् पूर्वपदस्य पुल्लिङ्गवत् भवति उत्तरपदे क इत्यस्य योजनं क्रियते अन्यदस्ति चेत् यथा ह्रस्व इकारान्ताः ह्रस्व उकारान्ताः सन्ति चेत् केवलं पूर्वपदस्य पुल्लिङ्गवत् भवति तीक्ष्णा बुद्धिः यस्य सः तीक्ष्णबुद्धिः श्रुता कीर्तिः यस्य सः श्रुतकीर्तिः दत्ता धेनुः यस्मै सः दत्तधेनुः पतिता रज्जुः यस्मात् सः पतितरज्जुः पूर्वपदस्य पुल्लिङ्गवद् रूपं भवति उत्तरपदे कोऽपि विकारः नास्ति द उत्तरपद डस् नाट् चेञ्ज् द पूर्वपदस्य तीक्ष्णा तीक्ष्ण श्रुता श्रुत दत्ता दत्त पतिता पतित इति भवति अवगतं यदि आकारान्तः पूर्वपदस्य सर्वत्रापि पूर्वपदस्य पुल्लिङ्गवद् भवति तत्र विशेषः नास्ति if you are doing the bahuvrihi for strilinga words पूर्वपदस्य सर्वदा पुल्लिङ्गवद् रूपं भवति उत्तरपदम् आकारान्तमस्ति चेत् ह्रस्वः भवति ई उ ऋकारान्तमस्ति चेत् क इति योजनं क्रियते इकारान्त उकारान्तमस्ति चेत् किमपि न क्रियते इति नियमः नौ अत्र सर्वत्रापि पुल्लिङ्गस्य एव उक्तं स्त्रीलिङ्गे नपुंसकलिङ्गे अपि भवति तदेकम् अंशम् अस्तु अग्रे वक्ष्यामि
इदानीं महत् शब्दः, महत् शब्दस्य विषये अपि कर्मधारय समासे अस्माभिः वयं ज्ञातवन्तः। महत् इत्यस्य महा इति आकारान्तः भवति, बहुव्रीहि समासे अपि भवति, यथा कर्मधारये एवं बहुव्रीहि समासे अपि भवति। महत् बलं यस्य सः महाबलः, महान्तौ बाहू यस्य सः महाबाहुः, महती सेना यस्य सः महासेनः। त्रिषु अपि लिंगेषु, whatever the linga, if you have mahat shabda, then you will hear maha in the samastapada. महती माता यस्य सः महा मातृकः। उत्तरपदं ऋकारान्तम् अस्ति चेत् क इति भवति, पूर्वपदे महामातृकः। महान् कायः यस्य सः महाकायः। महत् शब्दस्य महा इति भवति समस्तपदे। अभ्यासात् पूर्वम् एतदपि वक्ष्यामि। लिङ्गत्रये समस्तपदम् अत्रापि भवति, अतः अधीतविद्यः, अधीतविद्या, अधीतविद्यम्। महाबलः, महाबला, महाबलम्। प्राप्तलक्ष्मीकः, प्राप्तलक्ष्मीका, प्राप्तलक्ष्मीकम्। प्राप्ता लक्ष्मीः येन सह, प्राप्ता लक्ष्मीः यया सा, प्राप्ता लक्ष्मीः येन तत्। लिङ्गत्रये अपि भवति, but you should first arrive at the pratipadika and then look at the linga. So pratipadikam praptum niyamah sarvatra samanah. पूर्वपदस्य पुल्लिङ्गवत् करणीयम्, उत्तरपदस्य ह्रस्वः आदौ करणीयः. So अधीतविद्या is there. अनन्तरं लिङ्गम् अनुसृत्य अधीतविद्यः, अधीतविद्या, अधीतविद्यम्। अत्रापि प्राप्तलक्ष्मीकः, प्राप्तलक्ष्मीका, प्राप्तलक्ष्मीकम्। दृष्टमातृकः, दृष्टमातृका, दृष्टमातृकम्। त्रिषु लिङ्गेषु अपि भवति, किन्तु आदौ पुल्लिङ्गस्य अभ्यासं कुर्वन्तु, otherwise you will get confused. So that process should be followed everywhere. Convert the purvapada into pullinga pratipadika and make the changes in uttarapada. Then based on the linga you can have in all three lingas. Avagatam. Idanim kinchid abhyasam kurmah. Datta dakshina yasmai saha. Sharada. Just right shot, another opportunity. Water infection, another opportunity. No roof, another opportunity. So you have to. Shobha Magini. दत्त दक्षिणः, दत्त दक्षिणः, दत्ता दक्षिणा यस्मै सः दत्त दक्षिणः. सो दत्ता इत्यत्र दत्त, दक्षिणा इत्यत्र दक्षिण, दत्त दक्षिणः. सुजाता भगिनी. महती विद्या यस्य सः, महाविद्यः, महाविद्यः. सम्यक्. महती इत्यत्र महा इति भवति, विद्या इत्यत्र विद्या, महाविद्यः. सुधा भगिनी. अभ्यस्तकलः, अभ्यस्तकलः. सम्यक्. अभ्यस्ताः कलाः येन सह, he who has practiced the different arts, kala. So अभ्यस्तकलः, अभ्यस्तकला. बह्व्यः पत्न्यः यस्य सः, बहु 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 अत्र पत्नी, पत्नीकः. सम्यक्. बहुपत्नीकः. बह्व्यः पत्न्यः यस्य सः बहुपत्नीकः. उत्तमम्.
जयश्री भगिनी नष् नष्टलक्ष्मीकः नष्टलक्ष्मीकः उत्तमम् नष्टा लक्ष्मीः यस्य सः he whose wealth is lost नष्टलक्ष्मीकः सुन्दरी आकृतिः यस्य सः अनन्तकृष्णन् महोदय सुन्दर सुन्दर आकृतिः सुन्दर आकृतिकः कप्रत्ययः भवति सुन्दर आकृतिकः भवेत् इति नास्ति यतोहि इकः ह्रस्व इकारान्तः सुन्दराकृतिः इत्यपि भवति सुन्दराकृतिः इति सुन्दराकृतिः ईकारान्तः अस्ति चेत् निश्चयेन कप्रत्ययः भवति सुन्दराकृतिः पुरुषः सुन्दरी आकृतिः यस्य सः he whose form is beautiful भग्ना आशा यस्य सः पद्मनाभन महोदय भग्ना आशा भग्नाशः भग्नाशः सम्यक् भग्न आश भग्नाश भग्नाशः भग्ना आशा यस्य सः भग्नाशः उत्तमम् इदानीं विग्रहवाक्यं वदन्तु जितसेनः सुजाता भगिनी जिता सेना येन सह उत्तमं जिता सेना येन सह जितसेनः he who has conquered an army अन्ये केपि वक्तुमिच्छन्ति महामतिः उमा भगिनी महती मदी यस्य सा यस्याः सा यस्याः सा अपि भवति यस्य सः अपि भवति उभयं समानं महती मतिः यस्य सः महामतिः सम्यक् दीर्घनासिकः राजलक्ष्मी भगिनी दीर्घा नासिका यस्य सः उत्तमं दीर्घा नासिका यस्य सः दीर्घनासिकः उमादेवी भगिनी जातदुहितृकः जातः दुहितृः दुहिता दुहित्रा दुहिता I'm not getting दुहिता दुहिता यस्य सः सम्यक् दुहिता इत्यस्य पुत्री इत्यर्थः यथा माता एवं दुहिता मातृशब्दः माता मातरौ मातरः एवं दुहिता दुहितरौ दुहितरः पुत्री इत्यर्थः जाता दुहिता यस्य सः जातदुहितृकः अर्जितश्रीकः अर्जिता श्रीः येन सह अर्जितश्रीः येन सह सम्यक् अर्जिता श्रीः येन सह अर्जितश्रीकः उत्तमम् अन्तिमं महाभाग्यः प्रिया भगिनी महद्भाग्यः यस्य सः महत् भाग्यः भाग्यं यस्य सः महत् भाग्यं यस्य सः महाभाग्यः भाग्यशब्दः नपुंसके महत् भाग्यं यस्य सः महाभाग्यः एवं स्त्रीलिङ्गपदानां बहुव्रीहिसमासे कः नियमः इति अस्माभिः ज्ञातम् how is ka pratyaya added for duhitrika because it is rikaranta if there is an ikaranta ukaranta or rikaranta shabda then we add the ka so duhitr ka evam patni ka shri ka if the uttarapada is ikaranta ukaranta or rikaranta strilinga then we add ka कः अर्थः अर्जित श्री कः जात दुहितृकः अर्जिता श्रीः अर्जिता is earned श्रीः is wealth
been earned. Jata duhita yasya saha. He to whom a daughter is born. He who has had a daughter. So dirgha nasika, how is kapratyaya coming? There the word itself is nasika. Okay. Nasika ityasya nos ityartha. Okay. So there is no separate ka there. So nasika has become nasika with rasva. So jata duhita yasyaha sa is also correct. Yeah, if you're saying jata duhitrika, so she who has had a daughter. Jata duhitrika ityapi bhavati. Satyam. Okay. So adya atra, I think we'll stop here. I wanted to do vyadhikarana bahuvrihi, which we will do in the next class. So adya strilinga padam bahuvrihau kim bhavati? Purva padam pullingavat rupam bhavati. Uttara padam akarantam chet hrasvaha. I u rikarantam chet kapratyayah bhavati. अन्यदस्ति चेत् तथैव भवति. इ उ ह्रस्वः अस्ति चेत् तथैव भवति इति. महत् शब्दः पूर्वपदमस्ति चेत् आकारादेशः महा इति भवति इत्यपि ज्ञातवन्तः. अद्य पुनः अन्यान् अभ्यासान् ददामि. तस्य विग्रहवाक्यं समस्तपदं लिखन्तु, येन स्पष्टता भवति. मङ्गलं करोमि. अनन्तरं प्रश्नाः सन्ति चेत् वदामि. गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे. न गुरोः परमं शिशुरस्मि, गुरोर्मतिरस्ति गुरौ मम पाहि गुरो. एकः प्रश्नः, there was one this naigamarthaka, dushtamargaka, all these are similar. Yes, the ka, adding the ka is a standard feature of bahuvrihi. Actually, you can add ka to all bahuvrihi samasas. Okay, you can say pitambarakaha, veerapurushakaha, dattadhanakaha. Ka can be added optionally to all bahuvrihi samasas, but in some cases we add it compulsorily. For example, when the strilinga is ikaranta, ukaranta, rikaranta, we have to compulsorily add it. Therefore, I mentioned it. Generally, if you find there is a samasa which is ending in that ka, okay, whereas there is an extra ka, it is likely to be bahuvrihi. So having that ka is an identifying feature of bahuvrihi. Okay. So nasika is a different word. Nasika, the word originally has a ka. So it does not belong to this category. What I'm saying is where there is an extra ka in addition to what you have in the avayava padas. How is jitasenaha strilinga padam? Jitasena, the two components are strilinga. Sena is strilinga. Jita sena yena saha. He by whom an army was conquered. Anyah ekam prashnamaham prashnasya uttaram datum ichhami. There was one case, Shrutakirtihi. So there was a question, it is already a name. So it is not a, how can it be in three lingas or whatever. So it need not necessarily be a name. Shrutakirtihi can be used as an adjective. Okay, Shrutakirtihi Ramaha. So Rama, whose fame is heard everywhere. Athava Shrutakirtihi Sita. You can use that as a Visheshana. The thing is, sometimes we use Visheshanas also as names. For example, there are people who are named Sundari. Okay. So there it is not a Visheshana because, I mean, you are using an adjective as a name. But then Sundara is by its Swabhava an adjective. So similarly, Shrutakirtihi is an adjective. Any person whose fame, who is well known can be called Shrutakirti. It can also be used as a name for somebody.
There's one more question. So there is, they keep girls' names as Raga or Deepa, which are actually Pullinga. Are they Bahuvrihi Samasa? There is no Samasa there, unfortunately. It happens sometimes, like Savita also. So there are many Samskrita words which are Pullinga in Samskrita, but which are commonly used as Strilinga words. So there is no samasa there. For these at least there is no samasa, so you cannot say that they are correct according to Samskrita. So if there is a Bahuvrihi samasa, then you can put it in all three lingas. For these, it is not the case. Any other questions? I think I covered most of them. If there is something else, I'll definitely cover it in the next class, or you can also email to sanskritfromhome@vyomalabs.in. We'll meet tomorrow. Dhanyavada.